पुनस्त्वा त्वा पुनः पुनस्त्वादित्या आदित्यास्त्वा पुनः पुनस्त्वादित्या आदित्या आदित्यास्त्वा त्वादित्या रुद्रा रुद्रा आदित्यास्त्वा त्वादित्या रुद्रा आदित्या रुद्रा रुद्रा आदित्या आदित्या रुद्रा वसवो वसवो रुद्रा आदित्या आदित्या रुद्रा वसवः रुद्रा वसवो वसवो रुद्रा रुद्रा वसवः सकं संवसवो रुद्रा रुद्रा वसवः वसवः सकं संवसवो वसवः समिन्धतामिन्धताकं संवसवो वसवः समिन्धतामिन्धताकं सकं समिन्धतां पुनः पुनरिन्धताकं सकं समिन्धतां पुनः पुनः पुनरिन्धतामिन्धतां पुनर्ब्रह्माणो ब्रह्माणः पुनरिन्धतामिन्धतां पुनर्ब्रह्माणः पुनर्ब्रह्माणो ब्रह्माणः पुनः पुनर्ब्रह्माणो वसुनीधव